वन अर्थ वन हेल्थ एडवांटेज हेल्थ केयर इंडिया इत्येतस्य सम्मेलनस्य उद्घाटनं करिष्यति प्रधानमंत्री मोदी। द्विदिनात्मके अत्र कार्यक्रमे वैश्विक स्वास्थ्य संरचनां निर्मातुं वैश्विक सहभागिता विषये बलं प्रदास्यते। सौराष्ट्र तमिल संगमम इति सम्मेलनस्य समापन समारोहे अद्य प्रधानमंत्रिणः संबोधनम्। एकं भारतं श्रेष्ठं भारतम् इति भावना दृशा आयोज्यमानमस्ति सम्मेलनम्। गुजरातम अथ तमिलनाडु राज्यम अंतरा संस्कृति रिक्थाधारितः अस्ति अयम् उत्सवः। प्रधानमंत्रिणः नरेन्द्र मोदिनः मन की बात कार्यक्रमस्य शततमं संस्करणम् उपलक्ष्य अद्य राष्ट्रीय सम्मेलनायोजनम्। उपराष्ट्रपतिः करिष्यति उद्घाटनम्। केन्द्रीय मंत्री अश्विनी वैष्णवः अथ अनुराग सिंह ठाकुरः समापन सत्रं संबोधयिष्यतः। स्मारक प्रैष चिटिकायाः मन की बात कार्यक्रमाधारितस्य स्मारक पणकस्य च करिष्यते विमोचनम्। कर्णाटक विधानसभा निर्वाचनम् उद्दिश्य अद्य भाजपा दल समर्थने बेलगावी बागलकोट जनपदयोः प्रचारं करिष्यति राजनाथ सिंहः। योगी आदित्यनाथः मांड्या विजयपुरा स्थलयोः करिष्यति निर्वाचन प्रचारम्। कांग्रेस दलाय तावत् मल्लिकार्जुन खड़गे अथ प्रियंका गांधी प्रचारम् समाचरतः। जेडीएस नेतृभिः अपि सजवम् प्रचारः विधीयमानः अस्ति। पंजाबस्य पूर्व मुख्यमंत्री शिरोमणि अकाली दलस्य नेतुः प्रकाश सिंह बादलः गतदिने निधनं गतः। द्विदिनात्मकः राष्ट्रीय शोकः घोषितः। राष्ट्रपतिः प्रधानमंत्री अथ अनेके दलनेतारः दुःखं प्रकटितवन्तः। सूडाने ऑपरेशन कावेरीत्यभियानं प्रचाल्यमानं। सूडान पोतात् विशेष विमानद्वयेन जेद्दां समानीताः सार्धद्विशताधिक भारतीय नागरिकाः। विदेश राज्यमंत्री वी मुरलीधरनः यात्रिणां स्वागतं कृतम्। अपि च आईपीएल क्रिकेट स्पर्धा मालिकायाम् अद्य रॉयल चैलेंजर्स बैंगलोर दलस्य क्रीडा कोलकाता नाइट राइडर्स दलेन समं भविष्यति। गतदिने क्रीडिते द्वन्द्वे गुजरात दलेन मुंबई इंडियंस वृन्दं 55 धावनांकैः पराभूतम् आसीत्। अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ वार्ताः। प्रधानमंत्री नरेन्द्र मोदी अद्य नवदिल्ल्यां ऐषमः एडवांटेज हेल्थ केयर इंडिया इत्येतस्य सम्मेलनस्य षष्ठं संस्करणं दृश्यश्रव्य तंत्र माध्यमेन उद्घाटयिष्यति। आयोजनावधौ पारिस्थितिकी तंत्रीय निर्माणस्य अथ स्वास्थ्य संबद्धानां विभिन्नानां हितधारकानां मध्ये वैश्विक सहयोग समेधनम् उद्दिश्य चर्चा भविष्यति। कार्यक्रमे मुख्यरूपेण रोगिणां स्वास्थ्य सेवा कार्यबलानां च गतिशीलतायां ध्यानं केन्द्रितं भविष्यति। अत्र सम्मेलने सप्ततिदेशानां प्रायः 25 प्रदर्शकाः 500 च वैदेशिक प्रतिनिधयः उपस्थास्यन्ति। प्रधानमंत्री नरेन्द्र मोदी अद्य प्रातः 10:30 दृश्यश्रव्योपवेशन माध्यमेन सौराष्ट्र तमिल संगमम इत्येतस्य सम्मेलनस्य समापन समारोहं संबोधयिष्यति। सौराष्ट्र तमिल संगमम इति समारोहः गुजरात तमिलनाडु प्रदेशयोर्मध्ये संस्कृतेः परम्परायाः च उत्सवं समाचरन् एकं भारतं श्रेष्ठं भारतम् इत्येनं दृष्टिकोणं सुदृढयति। एतमेव उद्देश्यं ध्यात्वा इतः प्राक् काशी तमिल संगमम इति सम्मेलनम् अपि आयोजितम् आसीत्। अस्मिन् सम्मेलने 10-दिवसीये संगमम् इति अत्र समारोहे प्रतिभागितां 3,000+ जनाः सौराष्ट्रात् विशेष रेलयानेन सोमनाथम् आगतवन्तः। कार्यक्रमः एषः एप्रिल मासस्य 17 दिनांके प्रारब्धः आसीत्। पंजाब प्रदेशस्य मुख्यमंत्रीचरस्य शिरोमणि अकाली दलस्य संरक्षकस्य प्रकाश सिंह बादलस्य मोहाली नगरे देहावसानं जातम्। मंगलवासरे रात्रौ प्रायः 10:30 95-वर्षीयः प्रकाश सिंह बादलः प्राणान् अत्यजत्। प्रकाश सिंह बादलः श्वास समस्यायाः सप्ताहानन्तरं मोहाली स्थिते चिकित्सालये प्रवेशितः आसीत्। इतः पूर्वं गतवर्षे सः कोरोना संक्रमणेन संक्रमितः आसीत्। यो हि लुधियाना नगरस्य एकस्मिन् चिकित्सालये चिकित्सानन्तरं स्वास्थ्यलाभम् अप्राप्नोत्। अवधेयं यत् प्रकाश सिंह बादलः 5 पंजाब प्रदेशस्य मुख्यमंत्रिपदाय चितः आसीत्।
तेन स्वीया राजनैतिक यात्रा 50-29 दशाब्द्यां प्रारब्धा आसीत। राष्ट्रपति पदासीना द्रौपदी मुर्मू प्रकाश सिंह बादल से निधनम अनुशोचितवती। एकस्मिन् संदेशे राष्ट्रपतिना कथितं यत् श्री प्रकाश सिंह बादल स्वतंत्रतायाः पश्चाद्वर्तिषु वरिष्ठेषु राजनीतिज्ञेषु एकतमः आसीत्। यद्यपि सार्वजनिक सेवा प्रसंगे तदीयं अनुकरणीयं जीवनं पंजाब प्रदेशं यावत् एव प्रायः सीमितं आसीत्, परं सकले अपि देशे तदीयं सम्मानं भवति स्म। तदीय निधने एकं शून्यं समुत्पन्नं जातं। तस्य परिवारं प्रशंसकांच प्रति मदीयाः हार्दिक संवेदनाः। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रकाश सिंह बादलस्य निधने शोकः प्रकटितः। ट्वीट संदेश माध्यमेन प्रधानमन्त्रिणा कथितं यत् प्रकाश सिंह बादलवर्यस्य निधनेन अत्यन्तं दुःखं जातम्। सः भारतीय राजनीत्यां उल्लेखनीयः राजनेता आसीत्। अस्माकं देशाय तस्य महदवदानम् अस्ति। तेन पंजाब प्रदेशस्य प्रगतये महत् प्रयासाः कृताः, सहैव संकटकालेपि प्रदेशाय साहाय्यं दत्तम्। प्रकाश सिंह बादलवर्यस्य दिवंगतिः मह्यं वैयक्तिक क्षतिरपि अस्ति। अहं नैकेभ्यः वर्षेभ्यः तेन सम्बद्धः आसम्। अस्माकं नैकानि संस्मरणानि सन्ति, येषु तस्य बुद्धिवैलक्षण्यं प्रत्यक्षगोचरम् अस्ति। तस्य परिवारजनेभ्यः प्रशंसकेभ्यश्च संवेदनाः। कर्णाटके विधानसभा निर्वाचनाय प्रचारः सजवं प्रवर्तते। प्रदेशे मे मासस्य दशमे दिनांके मतदानं भविष्यति। नैकेषां राजनीतिक दलानां प्रमुख प्रचारकाः निखिले हि प्रदेशे जनसभाः मार्ग प्रदर्शनीं च विदधति। भारतीय जनता पार्टीति दलस्य वरिष्ठः नेता प्रधानमन्त्री नरेन्द्र मोदी श्वः भाजपा दलस्य कार्यकर्तॄन् अन्तर्जालीय माध्यमेन सम्बोधयिष्यति। तत्रैव भाजपा दलस्य वरिष्ठ नेता रक्षामन्त्री राजनाथ सिंहः अद्य बेलगावी बागलकोट जनपदयोः निर्वाचन प्रचारं विधास्यति। तत्रैव कांग्रेस दलमपि मतदातॄन् आक्रष्टुं महत् प्रयतते। दलस्य राष्ट्रियः अध्यक्षः मल्लिकार्जुनः खड्गे, प्रदेशाध्यक्षः डीके शिवकुमारः, वरिष्ठ नेता सिद्धारमैया विभिन्नेषु स्थानेषु निर्वाचन जनसभाः सम्बोधयन्ति। अनेन सह दलस्य राष्ट्रिय नेतारः अपि स्व स्व प्रत्याशिनां पक्षे प्रचारे व्यापृताः सन्ति। अनेन सहैव जनता दल सेक्युलर दलमपि प्रदेश प्रशासने प्रत्यागन्तुं प्रयतते। दलस्य शीर्षः नेता देवेगौड़ा दलस्य प्रत्याशिभ्यः निर्वाचन प्रचारं करोति। प्रसार भारती अद्य नवदिल्ल्यां मन की बात कार्यक्रमस्य शततमीं श्रृंखलामालक्ष्य राष्ट्रिय सम्मेलनम् आयोक्ष्यति। सम्मेलनस्य उद्घाटन सत्रे उपराष्ट्रपतिः जगदीप धनखड़ वर्यः, सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः उपस्थास्यतः। उद्घाटन सत्रे अत्र चत्वारि सत्राणि आयोजयिष्यन्ते, येषु मन की बात कार्यक्रमस्य अन्तर्गतं प्रधानमन्त्रिणा प्रसारिताः चर्चाः अवलम्ब्य व्यापक विमर्शो भविष्यति। एतेषु सत्रेषु समग्रेपि देशे मन की बात कार्यक्रमस्य कीदृशः प्रभावः दृश्यमानः अस्ति इत्येतस्य अपि उल्लेखः भविष्यति। लद्दाखे यूनां कृते आयोक्ष्यमाणात् Y20 सम्मेलनात् प्राक् तत्र अद्य प्रभृति मन्त्रणा आयोजयिष्यते। त्रिदिनात्मके अत्र उपवेशने प्रायः शतं युवा प्रतिनिधयः विभिन्नेषु कार्यक्रमेषु सहभागितां करिष्यन्ति। एतेषु कार्यक्रमेषु खेलोद्यमशीलता, कला, चिकित्सा सहिताः क्रीडाविधाः आयोजयिष्यन्ते, यत्र विभिन्नानां पृष्ठभूमि सम्बद्धानां स्थानीय यूनां समावेशनाय विशेषतः अवधानता प्रदास्यते। विदेश मन्त्रालयेन सूचितं यत् कावेरी अभियानान्तर्गतं सूडानतः भारतीयानां प्रत्यावर्तन प्रक्रिया प्रारब्धा। विदेश मन्त्रालयस्य प्रवक्ता अरिन्दम बागची कथितवान् यत् INS सुमेधा इति जलपोतः सूडानतः सऊदी अरब देशस्य जेद्दा स्थलं प्रति प्रस्थितः अस्ति। तेन सूचितं यत् INS तेग जलपोतः अपि कावेरीत्यभियानेन सम्मिलितः जातः। INS तेगपोतः अधिकारिभ्यः अथ सूडाने निरुद्धेभ्यः भारतीयेभ्यः आवश्यकसाहाय्येन समं पोर्ट सूडानस्य पत्तनं प्राप्तः।
अधुना यावत् विशेष विमानाभ्यां 650+ संख्याकाः भारतीयाः जेद्दा पर्यन्तं प्रापिताः। विमानपत्तने विदेश राज्यमंत्री वी मुरलीधर तेषां स्वागतम् अकरोत्। प्रथमे विमाने 48+ भारतीयाः, द्वितीये विमाने 21+ भारतीयाः आसन्। अनेन पोर्ट सूडान नगरस्थे दूतावास कार्यालये प्रयासः वर्धिष्यते। अस्मिन्नेव क्रमे सूडाने दिवसत्रयात्मकेन संघर्षविरामेण वैदेशिकेभ्यः नागरिकेभ्यः स्थानीयजनेभ्यश्च राजधानीं खार्तूमं गन्तुम् अवसराः उद्घटिताः सन्ति। विश्वस्वास्थ्यसंघटनेन प्रत्यादिष्टं यत् खार्तूम इति राजधान्यां जैविकसंकटः प्रवर्तमानः अस्ति। सूडानस्य खार्तूमे एकेन समूहेन प्रयोगशालायाः अधिग्रहणानन्तरं संकटस्य अयं प्रत्यादेशः प्रतिपादितः। दिल्ल्यां भारतीय जनता पार्टीति दलस्य अध्यक्षः वीरेन्द्रः सचदेवा कथितवान् यत् सहसा निरीक्षण प्रक्रियानन्तरं दिल्ल्याः जनैः सहैव भारतीय जनता पार्टीति दलमपि स्तब्धमस्ति। अनेन पुनरेकवारं मुख्यमन्त्रिणः अरविन्द केजरीवालस्य संवेदनशून्यत्वं लक्षितम्। भाजपा दलाध्यक्षः अकथयत् यत् कोरोना संक्रमणस्य काले प्रशासनेन नैकानि विकासकार्याणि धनाभावेन स्थगितानि। परं तस्मिन्नेव काले मुख्यमन्त्रिणा अरविन्द केजरीवालेन स्वीय गृहकार्यालय सौन्दर्यार्थं प्रायः 44 crore+ राशिः व्ययीकृतः। पार्टी के आम सीएम अरविन्द केजरीवाल जो कट्टर ईमानदार होने का झूठा दावा करते रहे हैं, आज फिर उनकी कलाई खुल गई। आप समझिए, इस आम आदमी ने अपने घर में 90 lakh के पर्दे लगवाए हैं, 6 crore के विलायती मार्बल लगवाए हैं जो वियतनाम से आए हैं, किचन बनाने में 1 crore से ज़्यादा का खर्च किया है, जो दरवाजे लगे हैं उनकी कीमत भी 11 crore से ज़्यादा है। हैरानी इस बात की है कि जब पूरी दिल्ली कोविड में अपनी जान बचाने के लिए लड़ रही थी, ऑक्सीजन के लिए तड़प रही थी, अपने इलाज के लिए तड़प रही थी, उस समय इन सब चीजों के ऑर्डर दिए। आईपीएल क्रिकेट स्पर्धा मालिकायां अद्य बेंगलुरु नगरस्य के एम चिन्नास्वामी क्रीडांगणे रॉयल चैलेंजर्स बेंगलोर कोलकाता नाइट राइडर्स दलयोः द्वंद्वः क्रीडिष्यते। चिन्नास्वामी क्रीडांगणे अस्याः श्रृंखलायाः 5 duels क्रीडिताः आसन्। गुजरात टाइटन्स दलेन मुंबई इंडियंस दलं 55 धावनांकैः पराजित्य अस्यां श्रृंखलायां 5th विजयं प्राप्नोत्। अस्मिन् द्वंद्वे मुंबई इंडियंस दलनायकः रोहित शर्मा पणकं विजित्य कन्दुकक्षेपणस्य निर्णयं विहितवान्। गुजरात दलेन 28 200 धावनांकानां लक्ष्यं स्थापितम्। प्रत्युत्तरे मुंबई दलेन 50 100 धावनांकाः एव समर्जिताः। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मंगलं भूयात्। भारतीय समुद्री विश्वविद्यालय, मर्चेंट नेवी और मरीन इंजीनियर